जागृहित्वं महादेव जागृहित्वं जागृहित्वम् जा वृषध्वजृहित्वमुमानाथ जगतां जा मङ्गलं कुरु श्रीचक्रराजनिलये शिशुचन्द्रचूडे મંજુમ નિરંજિત મેખલાર્ચે મંજીરગુજિત પદે મદલોલનેત્રે માતર્મહેશવ સુલારુડારુણ મનોહર દિવ્ય દેહે ಲೀಲಾವಲೋಕನವಶೀಕೃತ ವಿಶ್ವಗೇಹೇ ಬಾಲೇ ಬಲಾಧಕಚೇ ಬಲಭಿಕ್ಷಣ್ಯ ಬಾಲೇಂದು ಮೌಳಿ ದಯಿತೇ ತವ ಸುಪ್ರ ಸೌರಭ್ಯಲೋಲುಪಮೂವ್ರತ ಗೀತಸೋಭೀ ಪಂಕೇರು ಕವೋಟ ನವೋಷ್ಠಿಂಬ भूवल्लिकावलयितोत्पलपत्रवक्र पक्ष्मायताक्षियुगळे तव सुप्रभातम् मन्दारकुन्दहरिचन्दनपार्वणेन्दु मन्दाकिनी नव मन्दहास వందారురే సుప్రభాత ముగ్ధేందూ శేఖర విదగ్ధరవలంబ ముఖనాఖనకే వే దుధాబ్జి మధ్యమణి భూమి కదంబ వాటీ చి తవ సుప్రభాతం श्रीनाथ पद्मभवजिष्णुमुखामरेन्द्र सेवाविनं रचिरसः पतितो दतिष्ठन् वाग्देवता पठति तव सुप्रभातम् शेफालिका पुन्नागचम्पकदम्बसरो जगन्धैः आवाति शीतलपयः कणपूतवातः लेम्बालवाटिकविभो तव सुप्रभातम् सौगन्धिकानि निज चैत्र रथोद्भवानि सौवर्णपात्रनिहितानि ಮಲ ಕಾಪತಿ ಲೀಂ ಬಾಳವಾಟಿ ಕಿಭೋ ತವ ಸುಪ್ರವತೀ ಮೃದಂಗ ಮುರಳೀ ಮುರಜ ಪ್ರಭಿನ್ನ ಸಂಗೀತ ಸಂರಚಿತ ವಾದ್ಯ ಸೇತ ಗೀತ ಗಾಯಂತ್ನಲ್ಪಕ ೇುಂ ಬಾಳವಾಟಿ ಕವಿಫೋ ತವ ಸು ಪ್ರಭಾತನ್ನೇಸ್ತದಾಯಕೀನ ಬಂಧು ಶ್ರೀಕಂಠ ಶ್ರೀಕರ ಪ್ರೇಮ ಸಿಂಧು ಶ್ರೀ ಪಾರ್ವತಿ ಪ್ರಣಯ ಕೇಳಿ ಕಳಾ ನಿಶಾಂತ ಲೇಂ ಬಾಳವಾಟಿ ಕವಿಪೋ ತವ ಸುಪ್ರಭಾತ केदार श्रीगिरिचिदम्बरसेतुबन्ध वाराणश्रीपशुपतीश्वरथेनुकर्ण तीर्थेषु मोदमनवाप्य त्वमागतोऽत्र लेम्बालवाटिकविपो तव सुप्रभातम् पूजन्ति वृक्षशिखरेषु मुदा विहङ्गाः నందంతి సరసీషు మరళ శంఖా గుళితామరసీషు భృంగా బాళవాటి కవిపోతాత నృత్య సాంద్రతరుపూమిషు నీలక్రీడంతి చాద్వలత శురంగా जल्पन्ति पञ्जरसुकाः प्रसहन्ति कोकाः लेम्बालवाटिकविभो तव सुप्रभातम् पश्यन्ति यात्रिकजनास्तव गोपुराग्रम् आयान्ति भूसुरगणास्तव धर्मकुण्डम् जायन्ति तापसवदास्तव मन्त्रमूर्तिम् తవ సుప్రభాతం కైలాసవాస కరుణాం చితమందహాస కర్పూర కుందలకం సతనూ వికాస కళ్యాణపూర్ణ గుణమాన సచిద్దిలాస లీేం బాళవాటి కవి తవ సుప్రభాతం सारङ्गनाफनसारविमिश्रितोद कुम्भैर्कुमं कुमदपूर्वसुगन्धिगन्धैः पुष्पैः सुधूपनिकरैः फलबिल्बपत्रैः प्रातः समच्चनविधिं परिकल्पयन्ती एलालवङ्गयुगपत्लक ఖర్జూర పూంగకదళీ ఫదిర్యం ఆ రామమర్చయితుయతతీవీ బాళవాటిక విపో తవ సుప్రభాత ధృవ్వాళే యది ము విహరే మా స ప్రాప్నుయత్మనంగ आयुश्चियम् धियमधीतिमभीतिमासु लेम्बालवाटिकविभो तव सुप्रभतम् गिरिजाकुचकुम्भ तरुणेन्दुशतज्युतिमञ्जुतनो रविचन्द्र बृहत्कर दुर्वितया विजयी भववे मुलवाडपते। तरुणावरुणालयभूतपते शरणागतरक्षणचारुमते तरुणारुणपिङ्गजटाम् तु तटे विजयीभ भवे मुलबाणपते रविशोम बृहस्पतिशुक्रशनैश्चरभौमविदुम् तु दकेरुबुधास्तव भावु सदा विजयीभव वे मुलवाडपते पुरुहूतकृशानुकृतान्तनिशाचरवारिपवायुकुबेर शिवास्तव चारतङ्ग्रहणा दूषिता परिपालय वे मुलवाड विभो नगरेषु पुरन्दर मन्दिर सुन्दरवेश्मवितर्जिषु लोलदृश कथयन्ति विधस्तव दिव्यकथाः विजयीभवपते गीर्वाणपतिशंसेव्यम् गृहस्तम् गिराम् नितिम् गिरीशम् श्रीमनःकान्तम् राजेश्वरमुपात्महे